वंदे संस्कृत मातरम् सर्वेभ्यः सुप्रभातम् स्वस्ति श्री शुभकृत् नाम संवत्सरस्य श्रावण शुक्ल पंचम्याः मंगलवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य आगस्ट द्वितीय दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम् प्रवाचिका विशालाक्षी वार्ता संपादकः सामल मोहनः अद्यतन वार्ताः इंग्लैंड देशस्य बर्मिंगहाम नगरे संचाल्यमानासु कॉमनवेल्थ क्रीडा स्पर्धासु परह्यः पुरुषानां त्रिसप्तति केजी विभागे भारतस्य क्रीडाकारः अचिंत श्यूली महोदयः त्रयोदशाधिक त्रिशतम केजी भारम ऊढ्वा स्वर्ण पदकं साधितवान् एतेन भारतदेशः एतावता त्रीणि स्वर्णपदकानि साधितवान् इति देशरक्षणे सैनिकैः सह सुनकाः अपि क्वचित् विशेषसेवां कुर्वन्ति जम्मू काश्मीरस्य बारामुल्ला जनपदस्य वाणिगम्बाला प्रदेशे आक्सेल नाम सुनकः आतंकवादिनः ग्रहणे साहाय्यं कृत्वा तस्य बुशुंडी गुलिका प्रताडनेषु प्राणत्यागं कृतवान् इति गत जुलै मासस्य नवविंशतितमे दिनांके केंद्र सर्वकारेण आनीतस्य नूतन राष्ट्रीय विद्याविधानस्य वर्षद्वयं समाप्तम् इत्येतस्मिन् अवसरे केंद्र सर्वकारः ह्यः सर्वपाठशालानां क्रीडा पाठ्यांशेषु पञ्चसप्ततिः भारतीय ग्रामीण क्रीडाः समायोजितवान् महाराष्ट्र राज्यस्य प्रतीक्षा टोंड वाल्कन नामनी महिला एकस्मिन् SBI वित्तकोशे चतुरशीत्यधिक नवशतोत्तर एकसहस्रतमे वर्षे सेविका रूपेण प्रविश्य क्रमशः विद्याध्ययनं कुर्वती सप्तत्रिंशत् वर्षाणाम् अनन्तरं परिश्रमं कृत्वा अधुना सा तस्मिन् एव वित्तकोशे अधिकारिणी रूपेण कार्यं कुर्वती सर्वेषां सहृदयानां प्रशंसान् प्राप्नोति भारतराष्ट्रीयपताकायाः निर्मातुः श्रीमतः पिंगळि वेंकय्या महोदयस्य शतजयंती महोत्सवाः अद्य देहल्यां प्रचलिष्यन्ति अस्मिन् अवसरे मोदी महोदयः पिंगळि वेंकय्या महोदयस्य पत्रालय मुद्रिकायाः आविष्कारं कृत्वा तदनन्तरं मोदी महोदयः तस्य कुटुंबजनैः सह वार्तालापं करिष्यति इति स्वतंत्रतायाः अमृतमहोत्सवस्य अवसरे भारते पञ्चसप्तति जिल्ला परिषत् पाठशालानां सार्ध सप्तशत बालिकाः आजादी नाम अग्नियानमेकं निर्मितवत्यः अस्य मासस्य पञ्चदश दिनांकस्य अभ्यंतरे एतत् अग्नियानं अंतरिक्षं प्रति संप्रेषयितुं इस्रो वैज्ञानिकाः संसिद्धाः सन्ति तेलंगाणायाः भाग्यनगरे बृहन्नगरपालिका संस्था भालानगर शेखपेट टोलीचौकी प्रधानमार्गस्य पार्श्वे द्विचक्रिकानां निमित्तं मेघा संस्थायाः सहकारेण लघुमार्गमेकं परह्यः प्रयोगरूपेण निर्मितवती एषः मार्गः जनाकर्षकः अस्ति इति इति वार्ताः अद्यतनं सुभाषितं संसारतापदग्धानां त्रयो विश्रान्तिहेतवः अपत्यं च कळत्रं च सतां संगतिरेव च भावः अस्मिन् संसार सागर दुःखे नरस्य उपशमनार्थं त्रयः एव मार्गाः सन्ति नरस्य उत्तमपुत्राः उत्तमा भार्या सज्जनसांगत्यं च भवेयुः इति अस्तु।
श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु।